अथ श्रीगुरुगीता ऋषयः ऊचुः गुह्यात् गुह्यतरा विद्या गुरुगीता विशेषतः ब्रूहि न सूत कृपया शृणुमस्तत्प्रसादतः। सूत उवाच कैलासशिखरे रम्ये भक्तिसन्धाननायकं प्रणम्य पार्वती भक्ता शङ्करं पर्यपृच्छत। श्रीदेव्योवाच ॐ नमो देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षां प्रदेहि मे। केन मार्गेण भोः स्वामिन् देहि ब्रह्ममयो भवेत् त्वं कृपां कुरु मे स्वामिन् नमामि चरणौ तव। ईश्वर उवाच मम रूपासि देवि त्वं तत्प्रीत्यर्थं वदाम्यहं। लोकोपकारकः प्रश्नो न केनापि कृतः पुरा दुर्लभं त्रिषु लोकेषु तदशृणुस्व वदाम्यहं। गुरुं विना ब्रह्म नान्यत् सत्यं सत्यं वरानने। वेदशास्त्रपुराणानि इतिहासादिकानि च मन्त्रयन्त्रादिविद्याश्च स्मृतिरुच्चाटनादिकं शैवशाक्तागमादीनि अन्यानि विविधानि च अपभ्रंशकरानीह जीवानां भ्रान्तचेतसाम्। यज्ञो व्रतं तपोदानं जपस्तीर्थं तथैव च गुरुतत्त्वं विज्ञाय मूढस्ते चरते जनः। गुरुर्बुद्ध्यात्मनो नान्यत् सत्यं सत्यं न संशयः। तल्लाभार्थं प्रयत्नस्तु कर्तव्यो हि मनीषिभिः। गूढविद्या जगन्माया देहे चाज्ञानसम्भवा उदयो यत्प्रकाशेन गुरुशब्देन कथ्यते। सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात् देही ब्रह्म भवेत् यस्मात् त्वत्कृपार्थं वदामि ते। गुरुपादाम्बुजं स्मृत्वा जलं शिरसि धारयेत् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। शोषकं पापपङ्कस्य दीपनं ज्ञानतेजसां गुरुपादोदकं सम्यक् संसारार्णवतारकम्। अज्ञानमूलहरणं जन्मकर्मनिवारणं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत्। गुरोः पादोदकं पीत्वा गुरोरुच्छिष्टभोजनं गुरुमूर्तेः सदा ध्यानं गुरुमन्त्रं सदा जपेत्। काशीक्षेत्रं तन्निवासो जाह्नवी चरणोदकं गुरुः विश्वेश्वरः साक्षात् तारकं ब्रह्म निश्चितं। गुरोः पादोदकं यत्तु गयासो सोक्षयोवटः तीर्थराजप्रयागश्च गुरुमूर्तै नमो नमः। गुरुमूर्तिं अस्मरेण नित्यं गुरुनाम सदा जपेत्। गुरोराज्ञां प्रकुर्वीत गुरोरन्यत्र भावयेत्। गुरुवक्त्रस्थितं ब्रह्म प्राप्यते तत्प्रसादतः। गुरोर्ध्यानं सदा कुर्यात् कुलस्त्री स्वपतिर्यथा। स्वाश्रयं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनम्। एतत् सर्वं परित्यज्य गुरोनन्यभावयेत्। अनन्यश्चिन्तयन्तो मां सुलभं परमं पदं। तस्मात् सर्वप्रयत्नेन गुरोराराधनं कुरु। त्रैलोक्ये अस्फुटवक्तारो देव्याद्यसुरपन्नगाः गुरुवक्त्रस्थिता विद्या गुरुभक्तया तु लभ्यते। गुकारस्तन्धकारश्च ऋकारस्तेज उच्यते। अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः। ऋकारः प्रथमो वर्णो मायादिगुणभासकः। ऋकारो द्वितीयो ब्रह्म मायाभ्रान्तिविनाशनम्। एवं गुरुपदं श्रुष्टं देवानामपि दुर्लभं। हा हा हो हो गणेशैव गन्धर्वैश्च प्रपूज्यते। ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरोः पदम्। आसनं शयनं वस्त्रं भूषणं वाहनादिकं साधकेन प्रदातव्यं गुरुसन्तोषकारकम्। गुरोराराधनं कार्यं स्वजीवित्वं निवेदयेत्। कर्मणा मनसा वाचा नित्यम् आराधयेत् गुरुं।
दीर्घदण्डं नमस्कृत्य निर्लज्जौ गुरुसन्निधौ शरीरम् इन्द्रियं प्राणान् सद्गुरुभ्यो निवेदयेत् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत् कृमिकीटभस्मभुष्टा दुर्गन्ध्यमलमूत्रकं श्लेष्मरक्तं त्वचामांसं वञ्चयेन्न वरानने संसारवृक्षम् आरूढा पतन्तो नरकाणवे येन चैवोद्धृताः सर्वे तस्मै श्रीगुरुवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुरेव परब्रह्म तस्मै श्रीगुरुवे नमः। हेतवे जगतामेव संसारार्णवसेतवे प्रभवे सर्वविद्यानां शम्भवे गुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। त्वं पिता त्वं च मे माता त्वं बन्धुश्चं च देवता संसारप्रतिबोधार्थं तस्मै श्रीगुरुवे नमः। यत् सत्येन जगत् सत्यं यत् प्रकाशेन भाति तत् यदानन्देन नन्दति तस्मै श्रीगुरुवे नमः। यस्य स्थित्या सत्यमिदं यद्भाति भानुरूपतः प्रियं पुत्रादि यत्प्रीत्या तस्मै श्रीगुरुवे नमः। येन चेतयते हीनं चित्तं चेतयते नयं जाग्रत्स्वप्नं सुसुप्त्यादि तस्मै श्रीगुरुवे नमः। यस्य ज्ञानादि इदं विश्वं न दृश्यं भिन्नमेततः सदेकरूपरूपाय तस्मै श्रीगुरुवे नमः। यस्यामतं तस्य मतं मतं यस्य न वेदसः अनन्यभावभावाय तस्मै श्रीगुरुवे नमः। यस्य कारणरूपस्य कार्यरूपेण भाति यत् कार्यकारणरूपाय तस्मै श्रीगुरुवे नमः। नानारूपम् इदं सर्वं न केनाप्यस्ते भिन्नता कार्यकारणता चैव तस्मै श्रीगुरुवे नमः। यदङ्घ्रिं कमलदन्दं दन्दतापनिवारकं तारकं सर्वदा वदम्यः श्रीगुरुं प्रणमाम्यहम्। शिवे क्रुद्धे गुरुश्राता गुरो क्रुद्धे शिवो नहि तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत्। वन्दे गुरुपदद्वन्द्वं वाङ्मनश्चित्तगोचरं श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परं गुकारं च गुणातीतं रुकारं रूपवर्जितं गुणातीतस्वरूपं च यो दद्यात् स गुरुः स्मृतः। अत्रिणितः सर्वसाक्षी अचतुर्बहिरच्युतः अचतुर्वदनो ब्रह्मा श्रीगुरुः कथितः प्रिये। अयं मायाञ्जलिर्बद्धो दयासागरवृत्तये यद् अनुग्रहतो जन्तुसंसारमुक्तिभाक्। श्रीगुरोः परमं रूपं विवेकचक्षुषोऽमृतं मन्दभाग्या न पश्यन्ति अन्धाः सूर्योदयं यथा। श्रीनाथचरणद्वन्द्वं यस्यां दिशि विराजते तस्यै दिशे नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये। तस्यै दिशे शतशतमञ्जलिरेष आर्ये प्रक्षिप्यते मुखरितो मधुपैर्बुधैश्च। जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वोदयप्रलयनाटकनित्यसाक्षी। श्रीनाथादि गुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौ गङ्गपटुकत्रयं पदयुगं दूतीक्रमं मण्डलं। विरानद्वयश्च चतुष्कहस्ते नवकं वीरावली पञ्चकं श्रीमन्मालि निमन्त्रराजसहितं वन्दे गुरोरमण्डलम्। अभ्यस्तैः सकलैः सुदीर्घमनलैः व्याधिर्पदैर्दुष्करैः प्राणायामसतैर्नेककरणैर्दुःखात्मकैर्दुर्जयैः। यस्मिन्नभ्युक्ते विनश्यति बलिवायुः स्वयं तत्सनात् प्राप्तं तत्सहजं स्वभावम् अनिशं सेवत्वमेकं गुरुम्। स्वदेशिकस्यैव शरीरचिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं। स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं। यत् पादुरेण कनकाकापसंसारवारिधेः सेतुबन्धायते नाथं देशिकं तमुपास्महे। यस्माद् अनुग्रहं लब्ध्वा महद्ज्ञानमुत्सृजेत् तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धये। पादाब्जं सर्वसंसारदावानलविनाशकं ब्रह्मरन्ध्रे सदाम्भोज मध्यस्थं चन्द्रमण्डले
अकथादि त्रिरेखाब्जे सहस्रदलमण्डले हंसापाशत्रिकोणे च अस्मरेतन मध्यगङ्गुरुं सकलभुवनसृष्टिः कल्पिता शेषपुष्टिर्निखलनिगमदृष्टिः सम्पदाङ्गव्यर्थदृष्टिः अवगुणपरमाश्रितत्वपदार्थैकदृष्टिर्भवगुणपरमेश्वरमोक्षमार्गैकदृष्टिः सकलभुवनरङ्गस्थापनास्तङ्भयष्टिः सकलरसवृष्टितत्त्वमाला समष्टिः सकलसमयसृष्टिः सच्चिदानन्ददृष्टिः निवसतमयि नित्यं श्रीगुरोर्दिव्यदृष्टिः अग्निशुद्धसमन्तात् ज्वालापरिचकादिया मन्त्रराजविमं मन्ये अर्षपातमृत्युतः तदेजति तन्नेजति तद्दूरे तत्समीपके तदन्तरस्य सर्वस्य तदुसर्वस्य बाह्यतः अजोऽहं जरोऽहं च अनादिनिधनः स्वयम् अविकारश्चिदानन्द अनीयान् महतो महान् अपूर्वाणां परं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवम् आनन्दमव्ययम् श्रुतिः प्रत्यक्षमैतिह्य मनुमानश्चतुष्टयं यस्य चात्मतपो वेद देशिकं च सदा स्मरेत् मननं यत्त्वरं कार्यं तद्वदामि महामते साधुत्वं च मया दृष्ट्वा त्वयितश्रति साम्प्रतम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यस्तस्मै श्रीगुरुवे नमः यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं य एव सर्वसम्प्राप्तिस्तस्मै श्रीगुरुवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरुवे नमः स्थावरं जगमं चैव तथा चैव चराचरं व्याप्तं येन जगत्सर्वं तस्मै श्रीगुरुवे नमः ज्ञानशक्तिसमारूढस्तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाताय तस्मै श्रीगुरुवे नमः अनेकजन्म सम्प्राप्त सर्वकर्मविदाहिने स्वात्मज्ञानप्रभावेण तस्मै श्रीगुरुवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वं ज्ञानात् परं नास्ति तस्मै श्रीगुरुवे नमः मन्नाथः श्रीजगन्नाथो मद्गुरुस्ते जगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरुवे नमः ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोः कृपा गुरुरादिनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरुवे नमः सप्तसागरपर्यन्तं तीर्थास्नादिकं फलं गुरोरङ्घ्रपयोबन्धु सहस्रांशेन दुर्लभम् हरोरुष्ट्रे गुरुशाता गुरोरुष्ट्रेण कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत् गुरुरेव जगत्सर्वं ब्रह्मविष्णुशिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं ज्ञानविज्ञानसहितं लभ्यते गुरुभक्तितः गुरोः परतरं नास्ति ध्येयोऽसौ गुरुमार्गभिः यस्मात् परतरं नास्ति नेति नेतीति वैश्रुतिः मनसा वचसा चैव नित्यम् आराधयेत् गुरुं गुरोः कृपाप्रसादेन ब्रह्मविष्णुसदाशिवाः समर्थाः प्रभवादौ च केवलं गुरुसेवया देवकिन्नरगन्धर्वाः पितरो यक्षशारणाः मुनयोऽपि न जानन्ति गुरुशोषणे विधिं महाहंकारगर्वेण तपोविद्यावलान्विताः संसारकुहरावर्ते घटयन्त्रे यथा घटाः न मुक्ता देवगन्धर्वाः पितरो यक्षकिन्नराः ऋषयः सर्वसिद्धाश्च गुरुसेवापराङ्मुखाः ध्यानं शृणु महादेव सर्वानन्दप्रदायकं सर्वसौख्यकरं नित्यं भुक्तिमुक्तिविधायकम् श्रीमत्परब्रह्मगुरुं स्मरामि
श्रीमत्परब्रह्म गुरुं वदामि, श्रीमत्परब्रह्म गुरुं नमामि, श्रीमत्परब्रह्म गुरुं भजामि। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं, द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्, एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं, भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यं शुद्धं निराभासं निराकारं निरञ्जनं, नित्यबोधं चिदानन्दं गुरुं ब्रह्म नमाम्यहम्। हृदङ्गुजे कर्णकमध्यसंस्थे सिंहासने संस्थितदिव्यमूर्तिं, ध्यायेत् गुरुं चन्द्रकलाप्रकाशं चित्पुस्तकाभीष्वरं दधानं। श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं, वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं सान्द्रकृपानिधानम्। आनन्दम् आनन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं, योगीन्द्रमीड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यम् अहं नमामि। यस्मिन् सृष्टिस्थितिध्वंसनिग्रहानुग्रहात्मकं कृतं पञ्चविधं शश्वद्भासते तं नमाम्यहम्। प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं, वराभययुतं शान्तं स्मरेत्तं नामपूर्वकं। न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं, शिवशासनतः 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 शिवशासनतः। इदमेव शिवं तिदमेव शिदं तिदमेव शिवं तिदमेव शिवं, मम शासनतो मम शासनतो मम शासनतो मम शासनतः। एवं विधिं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं, तत्सद्गुरुप्रसादेन मुक्तोऽहमिति भावयेत्। गुरुदर्शनमार्गेण मनः शुद्धं तु कारयेत्, अनित्यं खण्डयेत् सर्वं यत्किञ्चित् आत्मगोचरम्। ज्ञेयं सर्वस्वरूपं च ज्ञानं च मन उच्यते, ज्ञानं ज्ञेयसमं कुर्यात् नान्यः पन्था द्वितीयकः। एवं श्रुत्वा महादेव गुरुनिन्दां करोति यः, स याति नरकं घोरं यावत् चन्द्रदिवाकरौ। यावत् कल्पान्तको देहस्तावदेवं गुरुं स्मरेत्, गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत्। हुङ्कारेण न वक्तव्यं प्राज्ञैः शिष्यैः कथञ्चन, गुरुरग्रे न वक्तव्यम् असत्यं च कदाचन। गुरुं त्वं कृत्य हुङ्कृत्य गुरुं निर्जित्य वादतः, अरण्ये निर्जले देशे स भवेत् ब्रह्मराक्षसः। मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि, कालमृत्युभयाद्वापि गुरुर्रक्षति पार्वती। अशक्ता हि सुराद्याश्च अशक्ता मुनयस्तथा, गुरुशापेन ते शीघ्रं क्षयं यान्ति न संशयः। मन्त्रराजमिदं देवि गुरुरित्यक्षरद्वयं, स्मृतिवेदार्थवाक्येन गुरुः साक्षात् परं पदम्। श्रुति स्मृति अविज्ञाय केवलं गुरुसेवकाः, ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः। नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत् परं, सर्वब्रह्म निराभासं दीपो दीपान्तरं यथा। गुरोः कृपाप्रसादेन आत्मारामं निरीक्षयेत्, अनेन गुरुमार्गेण स्वात्मज्ञानं प्रवर्तते। ब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकं, स्थावरं जगमं चैव प्रणमामि जगन्मयम्। वन्देऽहं सच्चिदानन्दं भेदातीतं सदा गुरुं, नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं। परात्मरं सदा ध्येयं नित्यम् आनन्दकारकं, हृदयाकाशमध्यस्थं शुद्ध अस्फटिकसन्निभम्। अस्फटिकप्रतिमारूपं दृश्यते दर्पणे यथा, तथात्मनि चिदाकारं आनन्दं सोऽहम् इत्युतः। अङ्गुष्ठमात्रपुरुषं
ध्यायतश्चिन्मयं हृदि तत्र अस्फुरति भावो यः शृणुतं कथयाम्यहम् अगोचरं तथागम्यं नामरूपविवर्जितं निःशब्दं तद्विजानीयात् स्वभावं ब्रह्म पार्वती यथा गन्धः स्वभावेन कर्पूरकुसुमादिषु शीतोष्णादिस्वभावेन तथा ब्रह्म च शाश्वतं स्वयं तथाविधो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटभ्रमरवत् तत्र ध्यानं भवति तादृशं गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत् पुण्डे पदे तथा रूपे मुक्तोऽसौ नात्र संशयः। श्रीपार्वत्युवाच पिण्डं किन्तु महादेव पदं किं समुदाहृतं रूपातीतं च रूपं किं एतत् आख्याहि शङ्कर। श्रीमहादेव उवाच पिण्डं कुण्डलिनीशक्तिः पदं हंसम् उदाहृतं रूपं बिन्दु ऋतिज्ञेयं रूपातीतं निरञ्जनम्। पिण्डे मुक्ता पदे मुक्ता रूपे मुक्ता वरानने रूपातीते तु ये मुक्तास्ते मुक्ता नाम संशय। स्वयं सर्वमयो भूत्वा परं तत्त्वं विलोकयेत् परात् परतरं नान्यत् सर्वमेतन्निरालयम्। तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः एकाकी निःस्पृहः शान्तः तिष्ठासेत् तत्प्रसादतः। लब्धं वाथनलब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टचेतसा। सर्वज्ञपदमित्याहुर्देही सर्वमयो बुधाः सदानन्दः सदा शान्तो रमते यत्र कुत्रचित्। यत्रैव तुष्टते सोऽपि स देशः पुण्यभाजनं मुक्तस्य लक्षणं देवि तवाग्रे कथितं मया। उपदेशः तथा देवि गुरुमार्गेण मुक्तिदः गुरुभक्तिस्तथा ध्यानं सकलं तव कीर्तितम्। अनेन यद् भवेत् कार्यं तद्ददामि महामते लोकोपकारकं देवि लौकिकं तु न भावयेत्। लौकिकात् कर्मणो यान्ति ज्ञानहीना भवार्णवम् ज्ञानी तु भावये सर्वं कर्म निष्कर्म यत्कृतम्। इदं तु भक्तिभावेन पठते शृणुते यदि लिखित्वा तत्प्रदातव्यं तत्सर्वं सफलं भवेत्। गुरुगीतात्मकं देवि शुद्धतत्त्वं मयोदितं भवव्याधिविनाशार्थं स्वयमेव जपेत् सदा। गुरुगीताक्षरैकं तु मन्त्रराजमिमं जपेत् अन्ये च विविधा मन्त्राः कलान्नार्हन्ति षोडशीम्। अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापप्रशमनं सर्वदारिद्र्यनाशनं कालमृत्युभयहरं सर्वसङ्कटनाशनं यक्षराक्षसभूतानां चोरव्याघ्रभयापहम् महाव्याधिहरं सर्वं विभूतिसिद्धिदं भवेत् अथवा मोहनं वश्यं स्वयमेवं जपेत् सदा। वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवः मेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलम्। कृष्णाजिने ज्ञानसिद्धिर्मोक्षश्रीर्व्याघ्रचर्मणि कुशासने ज्ञानसिद्धिः सर्वसिद्धिस्तु कम्बले। कुशैर्वा दूर्वया देवी आसने शुभ्रकम्बले उपविश्य ततो देवी जपेत् एकाग्रमानसः ध्येयं शुक्लं च शान्त्यर्थं
वश्ये रक्तासनं प्रिये अविचारं कृष्णवर्णं पीतवर्णं धनागमे उत्तरे शान्तकामस्तु वश्ये पूर्वमुखो जपेत् दक्षिणे मारणं प्रोक्तं पश्चिमे च धनागमः मोहनं सर्वभूतानां बन्धमोक्षकरं भवेत् देवराजप्रियकरं सर्वलोकवशं भवेत् सर्वेषां स्तम्भनकरं गुणानां च विवर्धनं दुष्कर्मनाशनं चैव सुकर्मसिद्धिदं भवेत् असिद्धं साधये कार्यं नवग्रह भयावहं दुःस्वप्नं नाशनं चैव सुस्वप्नफलदायकम् सर्वशान्तिकरं नित्यं तथा बन्धासु पुत्रदम् अवैधव्यं करं स्त्रीणां सौभाग्यदायकं सदा आयुरारोग्यम् ऐश्वर्य पुत्रपौत्रप्रवर्धनम् अकामतः स्त्री विधवा जपानमोक्षमवाप्नुयात् अवैधव्यं सकामात् लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशयेच्छापहारकम् सर्वबाधाप्रशमनं धर्मार्थकाममोक्षदं यं यं चिन्तये कामं तं तं प्राप्नोति निश्चितं कामस्य कामधेनुः कल्पनाकल्पपादपः चिन्तामणिः चिन्तितस्य सर्वमङ्गलकारकम् मोक्षहेतुर्जपेत नित्यं मोक्षश्रियं वाप्नुयात् भोगकामो जपेद्यो वै तस्य कामफलप्रदम् जपेत् शाक्तस्य सौरश्च गाणपतस्य विष्णवः शैवस्य सिद्धिदं देवि सत्यं सत्यं न संशयः अथ काम्यं जपे स्थाने कथयामि वरानने सागरे वा सरित्तीरेऽथवा हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटे च धातृमूले वा मठे वृन्दावने तथा पवित्रे निर्मले स्थाने नित्यानुष्ठानतोऽपि वा निवेदनेन मौनेन जपमेदं समाचरेत् अस्मशाने भयभूमौ तु बट्मूलान्तिके तथा सिद्ध्यन्ति धत्तूरे मूले चूतवृक्षस्य सन्निधौ गुरुपुत्रो वरं मूर्खस्तस्य सिद्ध्यन्ति नान्यथा शुभकर्माणि सर्वाणि दीक्षाव्रततपांसि च संसारमलनाशार्थं भवपाशनिवृत्तये गुरुगीताम्बसि स्नानं तत्त्वज्ञः कुरुते सदा स एव च गुरुः साक्षात् सदा सद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशयः सर्वशुद्धः पवित्रोऽसौ स्वभावादित्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रे पीठे वसन्ति आसनस्थः शयानो वा गच्छंस्तिष्ठन् वदन्नपि अश्वारूढो गजारूढः सुप्तो वा जागृतोऽपि वा शुचिमांसु सदा ज्ञानी गुरुगीता जपेन तु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते समुद्रे च यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाशः तथात्मा परमात्मनि तथैव ज्ञानी जीवात्मा परमात्मनि लीयते ऐक्येन रमते ज्ञानी यत्र तत्र दिवानिशम् एवं विधो महामुक्तः सर्वदा वर्तते बुधः तस्य सर्वप्रयत्नेन भावभक्तिं करोति यः सर्वसन्देहरहितो मुक्तो भवति पार्वती भुक्तिमुक्तिद्वयं तस्य जिह्वाग्रे च सरस्वती अनेन प्राणिनः सर्वे गुरुगीता जपेन तु सर्वसिद्धिं प्राप्नुवन्ति भुक्तिं मुक्तिं न संशयः सत्यं सत्यं पुनः सत्यं धर्म्यं साक्ष्यं मयोदितं गुरुगीता समं नास्ति सत्यं सत्यं वरानने एको देव एक धर्म
एकनिष्ठा परं तपः गुरोः परतरं नान्यत् नास्ति तत्त्वं गुरोः पदम्। माता धन्या पिता धन्यो धन्यो वंशः कुलं तथा धन्या च वसुधा देवी गुरुभक्तिः सुदुर्लभा। शरीरम् इन्द्रियं प्राणाश्चार्थ सजन बान्धवाः माता पिता कुलं देवी गुरुरेव न संशयः। आकल्पजन्मना कोट्या जप तपो व्रतः क्रियाः तत्सर्वं सफलं देवि गुरुसन्तोषमात्रतः। विद्या तपोबलेनैव मन्दभाग्याश्च ये नराः गुरुसेवां न कुर्वन्ति सत्यं सत्यं वरानने। ब्रह्मा विष्णु महेशाश्च देवर्षि पितृकिन्नरा सिद्धचारण यक्षाश्च अन्येप मुनयो जना। गुरुर्भावः परं तीर्थम् अन्यतीर्थं निरर्थकम् सर्वतीर्थाश्रयं देवी पादाङ्गुष्ठे च वर्तते। जपं हीनासनं कुर्वन् हीनकर्म फलप्रदं गुरुगीतां प्रयाणे वा संग्रामे रिपुसङ्कटे। जपन् जन्ममाप्नोति मरणे मुक्तिदायकं सर्वकर्म च सर्वत्र गुरुपुत्रस्य सिद्धयति। इदं रहस्यं नो वाच्यं तवाग्रे कथितं मया सुगोप्यं च प्रयत्नेन मम त्वं च प्रियात्विति। स्वामी मुख्य गणेशादि विष्णवादीनां च पार्वती मनसापि न वक्तव्यं सत्यं सत्यं वदाम्यहम्। अतीव पक्वचित्ताय श्रद्धाभक्तियुताय च प्रवक्तव्यमिदं देवि ममात्मासि सदा प्रिये। अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिके नरे मनसापि न वक्तव्या गुरुगीता कदाचन। संसारसागरसमुद्धरणैकमन्त्रं ब्रह्मादिदेवमुनिपूजितसिद्धमन्त्रं दारिद्र्यदुःखभवरोगविनाशमन्त्रं वन्दे महाभयहरं गुरुराजमन्त्रम्। ॐ जय जय श्रीस्कन्दपुराणे उत्तरखण्डे ईश्वर पार्वती संवादे गुरुगीता सम्पूर्णम्। ॐ तत्सत् सत्याः सन्तु मम अभीष्टकामा श्री सद्गुरु अर्पणमस्तु। श्री सद्गुरु अर्पणमस्तु। श्री सद्गुरु अर्पणमस्तु।